वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समयेषां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायकाचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां कृते परमलघुमंजूषायां धात्वर्थ निरूपणाख्ये प्रकरणे सकर्मकत्वादिलक्षणं नैयायिकमतञ्च नैयायिकमतस्य कश्चन भागः अत्र उच्यते अस्मिन् पाठे इति तदधिकृत्य अध्यापयिष्यामि। अयं त्रयोदशपाठः। तत्र मुख्यांशाः ये वर्तन्ते प्रतिपादयितुं ते इत्थं भवन्ति। अस्त्यादीनां धातुत्वसम्पादनं, सकर्मकत्वाकर्मकत्वलक्षणं, केषाञ्चन धातूनां धात्वर्थनिरूपणं, नैयायिकमतानुवादः तत्खण्डनञ्च। एतावता धात्वर्थविषये पूर्वस्मिन् पाठे मीमांसकानां मते फलं धात्वर्थः, व्यापारः प्रत्ययार्थः इत्यङ्गीकारे बहवः दोषाः समापतन्ति। तत्र लक्कर्मणि इति सूत्रादिविरोधः, तथैव व्यापारः प्रत्ययार्थः इत्युक्तौ पतति गच्छत्योः पर्यायतापत्तिः, तद्वारणाय पचादि समभिव्याहृतत्वादि विशेषणीयम् इत्यादि गौरवं। व्याकरणमते तु एते दोषाः न सम्भवन्ति न भवन्ति इत्येतत् सर्वं भवद्भिः अधीतं सुष्ठु गृहीतं च। तदुत्तरं क्रियाप्रसंगे तल्लक्षणं किमिति वाक्यपदीयोक्तरीत्या क्रियायाः लक्षणमपि प्रस्तुतं। ततः किं नाम सिद्धत्वं, किं नाम साध्यत्वम् इत्यनयोः लक्षणमपि भवद्भिज्ञातं। तत्रापि भूषणकारमते दोषसत्वात् ग्रन्थकारेण साध्यत्वं नाम निष्पाद्यत्वमेव इति सिद्धान्तितम्। अस्मिन् पाठे वयम् इतः अग्रे धातोः फलव्यापार उभयवाचकत्वे अस्ति इत्यादीनां सत्तामात्रार्थकत्वात् तत्र फलमात्र प्रतीतेः तेषां धातुत्वं न स्यात् इति तेषां धातुत्व संपादनं। ततः किं नाम सकर्मकत्वं किं नाम अकर्मकत्वम् इति पठित्वा नैयायिकमतमनूद्य तन्निराकरण प्रकारञ्च ज्ञास्यामः ग्रन्थकारमतेन। एवञ्च मुख्यांशाः यथा पूर्वमुक्ताः पुनः कथयामि। अस्त्यादीनां धातुत्व संपादनं, सकर्मकाकर्मकलक्षणं, धात्वर्थविषये नैयायिकमतस्य कश्चन भागः तत्खण्डनञ्च। तत्र प्रथमः अंशः अधुना प्रस्तूयते। अस्त्यादीनां धातुत्व उपपत्तिः अथवा क्रियात्व उपपत्तिः इति। अत्र एवं प्रश्नः भवति, भवदुक्तरीत्या यदा फलव्यापारौ धात्वर्थ, भवदुक्तरीत्या इत्युक्ते अस्मद् व्याकरणान् प्रति पूर्वपक्षी एवं पृच्छति। भवदुक्तरीत्या यदा फलव्यापारौ धात्वर्थः इति स्वीक्रियते तदा अस्ति, भवति, विद्यते इत्यादीनां सत्तारूप फलस्यैव प्रतीतेः तदतिरिक्तस्य कस्यापि व्यापाररूप क्रियायाः अप्रतीतेः कथं तेषां धातुत्वोपपत्तिः इति चेत् अत्र उत्तरं तान् प्रति अस्ति, भवति, वर्तति, विद्यतीनां सत्तार्थः सा च अनेककालस्थायिनी इति कालगत पौर्वापर्येण क्रमवती इति तस्याः क्रियात्वम्। सत्ता च इह आत्मधारणम्। अयमाशयः सत्तार्थे क्रमाभावात् आश्रित क्रमरूप क्रियात्वं न स्यात् इत्याक्षेप निराकरणाय अनेककालस्थायिनी इति विशेषणं दत्तम्। एवमपि सत्तायाः नित्यत्वेन क्रमजन्य समूह रूप क्रियात्वं न स्यात् इति तन्निवारणाय कालगत पौर्वापर्येण क्रमवती इति उक्तम्। एवञ्च कालगत पौर्वापर्यं सत्तायाम् आरोप्य तत्रापि क्रमः वक्तुं शक्यः इत्येव अर्थः अत्र। अन्यथा तु सत्तायाः नित्यत्वात्
तत्र जन्यत्वं न संभवति। तदेव वाक्यपदीयेपि उक्तम्। आत्मभूतः क्रमोऽप्यस्याः यत्रेदं कालदर्शनं पौर्वापर्यादिरूपेण प्रविभक्तमिव स्थितम् इत्युक्तम्। तेन इदं ज्ञातं कालगतपूर्वापर्यमादाय सत्तायां तदारोप्य क्रमः इति वक्तुं शक्यते तत्र। अस्तु, अधुना सकर्मकत्व अकर्मकत्व लक्षणं किम् इति निरूपयामः। तत्र अस्त्यादिधातवः अकर्मकाः इति व्यवहारः। अतः किं नाम सकर्मकत्वं, किं नाम अकर्मकत्वम् इत्यपि ज्ञातव्यं। तस्मात् प्रसंगात् निरूपयितुं प्राचीनोक्तलक्षणं ग्रन्थकारः एवम् अवधारयति। सकर्मकत्व अकर्मकत्वयोः सकर्मकत्वञ्च फलव्यधिकरणव्यापारवाचकत्वं। यथा भूषणसार इत्यादि ग्रन्थेषु प्राचीन इत्युक्ते दीक्षितादयः तैः यथा निरूपितं कौस्तुभादौ सकर्मकत्वञ्च फलव्यधिकरणव्यापारवाचकत्वं फलसमानाधिकरणव्यापारवाचकत्वम् अकर्मकत्वं। क्वचित्तु फलांशाभावाद् अकर्मकत्वं। यथा अस्त्यादौ केवलं सत्तादिरेव अर्थः फलांशस्य सूक्ष्मदृष्ट्या अप्रतीतेः। पूर्वोक्तलक्षणार्थं स्पष्टयामः। नाम फलव्यधिकरण इत्यादिकं यदुक्तं तस्य समन्वयं कथयामि। फलव्यधिकरणो यो व्यापारः तद्वाचकत्वं सकर्मकत्वं फलव्यधिकरणत्वं च अत्र फलनिष्ठ आदेयता निरूपित अधिकरणतावन्निरूपित आधेयता अभाववत्वं फल अनधिकरण वृत्तित्वम् इत्याशयः। फलव्यधिकरणम् इत्यस्य फल अनधिकरण वृत्तित्वम् इत्याशयः। अस्य एकत्र समन्वयं करोमि। पच्चादिधातु वाच्यं यत् फलं विक्लित्तिः तदधिकरणं तण्डुलादि, तदनधिकरणं यत् देवदत्तादि तद्वृत्तिभूत्कारादि व्यापारवाचकत्वात् पच्चादीनां सकर्मकत्वम्। एवमेव फलसमानाधिकरणं नाम फलाधिकरणवृत्तित्वं। यथा अस्त्यादिधातुवाच्यं यत् फलं सत्तादिः तदधिकरणं देवदत्तादि तदेव अधिकरणञ्च तदनुकूल आत्मधारणानुकूल व्यापारस्य इति तद्वाचकत्वात् अस्त्यादीनाम् अकर्मकत्वम् इति लक्षणसमन्वयः। सर्वस्य सुलभः अयम् अभिप्रायः यत् फलव्यापारयोः एकनिष्ठतायां धातुः अकर्मकः, तयोः धर्मिभेदे तु सकर्मकः इति सुलभतया भवद्भिः ग्रहीतुं शक्यते। मनसि इदमेव निधेयं। फलव्यापारयोः एकनिष्ठतायां धातुः अकर्मकः, तयोः धर्मिभेदे तु सकर्मकः इति। तेन गमेः फलस्य कर्तृनिष्ठत्वेपि नैव तस्य अकर्मकत्वं फलस्य कर्मस्थत्वेन च तयोः समानाश्रयत्वाभावात् इत्यनया रीत्या प्राचीनानां मते सकर्मकत्व अकर्मकत्व लक्षणं किमिति प्रदर्श्य स्वमतम् उपस्थापयति ग्रन्थकारः नागेशः। वस्तुतस्तु इत्यादिना तत्र मूले अस्ति वस्तुतस्तु शब्दशास्त्रीय कर्मसंज्ञकार्थान्वयर्थकत्वं सकर्मकत्वं तदनन्वयर्थकत्वं अकर्मकत्वम् इति। अयमर्थः अस्य व्याकरणशास्त्रीयः नाम शब्दशास्त्री इत्यस्य व्याकरणशास्त्रीयः यः कर्मसंज्ञकार्थः तदन्वयर्थकत्वं सकर्मकत्वं तद्विपरीतं तदनन्वयर्थकत्वं अकर्मकत्वम् इति एतादृश सकर्मकत्व स्वीकाराधि अध्यासिता भूमयः इत्यादौ अधिशीङ्गस्थासां कर्म इति सूत्रेण आधारस्य भूमेः कर्मसंज्ञा विधीयते। एतदर्थेन सह धात्वर्थस्य अन्वयो भवति। तेन धातोः सकर्मकत्वात् कर्मणि निष्ठाप्रत्ययो भवति इति भावः। एवं तर्हि जीवति इत्यादौ प्राणान् धारयति इत्यर्थेन शब्दशास्त्रीय कर्मसंज्ञक प्राणपदार्थान्वयर्थकत्वात् जीवति इत्यादावपि सकर्मकत्वं स्यात् इति तु नैव वक्तव्यं तथा नैव शङ्क्यञ्च। यतः अन्वितस्य अर्थ अत्र धात्वर्थत्वात् पृथग्रूपेण ज्ञातेन कर्मणा
ಅನ್ವಿತತ್ವಮೇವ ಅನ್ವಯಃ ನ ತು ಧಾತ್ವರ್ಥಾಂತರಭೂತೇನ. ಜೀವತ್ಯಾದೌ ತು ಪ್ರಾಣಾದಿರೂಪ ಕರ್ಮ ಧಾರಣ ಧಾತ್ವರ್ಥಃ ನಾಮ ಧಾತ್ವರ್ಥಾಂತರಭೂತ ಏವ ನ ತು ತಸ್ಮಾತ್ ಪೃಥಕ್ ಬುಧ್ಯತೆ ಇತಿ. एवञ्च जीवति इत्यादौ सकर्मकत्वं कुतो न भवति यतः अन्वितस्य अर्थः अत्र धात्वर्थरूपेणैव प्रतीयते, पृथक् रूपेण नैव ज्ञायते इत्यर्थः. तदुक्तं सुपः आत्मनक्यचिति सूत्रे भाष्ये अथास्य क्यजन्तस्य कानि साधनानि भवन्ति, अथास्य क्यजन्तस्य कानि साधनानि भवन्ति भावः कर्ता च. अथ कर्म नास्ति कर्म ननु चयम् इषि सकर्मको यस्यायम् अर्थे क्यज्विधीयते ननु चायम् इषिः नाम इषे धातुः सकर्मकः यस्य अयमर्थे क्यज्विधीयते अभिहितं तत्कर्मान्तरभूतं धात्वर्थः सम्पन्नः न च इदानीमन्यत् कर्मास्ति येन सकर्मकः स्यात् कथं तस्येयं सकर्मको भवति अपुत्रं पुत्रमिव आचरति पुत्रीयति माणवकम् इति. अस्त्यत्र विशेषः द्वे अत्र कर्मणि उपमान कर्मोपमेय कर्म च उपमान कर्मान्तरभूतमुपमेयेन कर्मणा सकर्मको भवति एवं जीवत्यादिष्वपि इति भाष्ये उक्तम्. अनेन भाष्येण इदं स्पष्टं यत् यदा धात्वर्थान्तरभूतं सम्पद्यते कर्म तदानीम् अकर्मकः इति. अतएव क्यजन्तस्य सकर्मकत्वं सम्पादयितुं द्वे कर्मणि इत्याद्युक्तं संगच्छते भाष्ये. द्वे यत्र कर्मणि उपमान कर्मोपमेय कर्म च इति तद् अस्मिन् पक्षे एव संगच्छते नान्यथा. अनया रीत्या नागेशमते किं नाम सकर्मकत्वं किं नाम अकर्मकत्वम् इति निरूप्य केषाञ्चन धातूनां तत्र अर्थाः वर्ण्यन्ते. कः अर्थः नाम किं फलं कश्च व्यापारः इत्यादि रीत्या तत्र ज्ञाधात्वर्थनिरूपणम् अधुना क्रियते. ग्रन्थकारः एवं कथयति तत्र जानातेः विषयतया ज्ञानं फलम् आत्मनः संयोगो व्यापारः. नाम जानातेः नाम इष्टिपोर्धातुनिर्देशे इति कथनात् ज्ञाधातोः विषयतया ज्ञानं फलम् आत्मनः संयोगः व्यापारः. अत्र फलतावच्छेदक संबंधः विषयता. तृतीयार्थः अवच्छिन्नत्वं तेन विषयता संबंधावच्छिन्न ज्ञानानुकूल व्यापारो ज्ञाधात्वर्थः इति निष्कर्षः. अतएव आत्ममनः संयोग रूप व्यापारस्य तत्र सत्वादेव मनोजानाति इत्युपपद्यते. आत्मा अत्र अंतःकरणं मनोपि तद्वृत्ति विशेष रूपम् आत्मा आत्मानं जानाति इत्यादौ अंतःकरणावच्छिन्नः कर्ता शरीरावच्छिन्नं कर्म इति कर्मवत् कर्मणा तुल्यक्रियः इति सूत्रे भाष्ये स्पष्टम्. तत्र भाष्ये द्वावात्मानौ अंतरात्मा शरीरात्मा च अंतरात्मा तत्कर्म करोति येन शरीरात्मा सुख दुःखे अनुभवति शरीरात्मा यत्कर्म करोति येन अंतरात्मा सुख दुःखे अनुभवति इति अवच्छेदक भेदेन कर्तृत्वं कर्मत्वं च स्पष्टमेव प्रतिपादितम्. तदेव उपाधि भेदेनापि इत्यादिकं वेदान्तिभिरपि उच्यते. अत्र भूषणकारा किं कथयन्ति इत्युक्ते आवरणभङ्गो विषयता वा फलं व्यापारस्तु ज्ञानमेव. भूषणकारस्य मतम् आवरणभङ्गः विषयता वा फलं व्यापारस्तु ज्ञानं. तत्र ग्रन्थकारमते व्यापारः आत्ममनस्संयोग व्यापारः इत्युक्तम्. एतस्य तु व्यापार भवति ज्ञानमेव. अस्य अयमाशयः प्रकृतस्य ज्ञानार्थक धातूनां सकर्मकत्व सिद्धये फलव्यापार उभयार्थकत्वं वक्तव्यं. तत्र फलं नाम आवरणभंग रूपं धातुना वाच्यं. घटादि प्रत्यक्षस्थले अंतःकरणं चक्षुरादि इंद्रिय माध्यमेन घटादि विषय देशं गत्वा तत्तद् विषयाकारेण परिणमति. अयं विषयाकार परिणाम एव अंतःकरणस्य वृत्तिरित्युच्यते. तया वृत्त्या
च आवरणभंगः जायते। आवरणं नाम विषयावच्छिन्न चैतन्याच्छादक ज्ञाननिष्ठ आवरक शक्तिः। नाम अस्य आवरणस्य पूर्वोक्ततया ज्ञानपद व्यवहर्तव्यतया वृत्त्याभंगः जायते स एव आवरणभंगः इति। इत्येतावता भूषणकारस्य मतं निरूपितं। तत्र भूषणकारमतखण्डनम् अधुना क्रियते। यदि आवरणभंगो विषयता वा फलं स्यात् व्यापारस्तु ज्ञानमिति स्वीक्रियेत तदा आवरणभंगस्य विषयतायाश्च उभयोः कर्मस्थत्वात् ज्ञाधातोः कर्मस्थक्रियकत्वापत्तिः। कर्मस्थफलक्रियायां हि कर्मवत् कर्मणा तुल्यक्रिया इति व्यवस्थया कर्ता हि कर्मवत् व्यवह्रियते। येन ज्ञायते घटः स्वयमेव इत्याद्य साधु प्रयोगस्य साधुत्वापत्तिः। धातुर्हि द्विविधो मतः कर्तृस्थक्रियकः कर्मस्थक्रियकश्च। यत्र हि धात्वभिव्यक्त्य व्यक्तवैशिष्ट्यं कर्तरि कर्मणि च उभयोरेव साधारण रूपेण लभ्यते तेन न दृश्यते घटस्वयमेव इत्यादि प्रयोगस्य असाधुत्वं धातोः कर्तृस्थक्रियकत्वात्। नाम दृश्यते घटस्वयमेव इत्यादि प्रयोगस्य न असाधुत्वम् इत्यर्थः। यत्र हि कर्मण्येव फलस्य अभिव्यक्तिः पतति न तु कर्तर्यपि तदा धातुः कर्मस्थक्रियकः संपद्यते। यथा विद्यते काष्ठं स्वयमेव इत्यादौ भेदरूप फलस्य न कदापि कर्तरि अवस्थितिः। ज्ञाधातोरपि धातुपस्थापित फलस्य उभयत्र कर्तरि कर्मणि च सत्वात् कर्तृस्थक्रियकत्वम् अस्ति न तु कर्मस्थक्रियकत्वम्। यदि हि आवरणभंगो विषयता वा फलत्वेन गृह्येत तदा तस्यापि कर्मस्थक्रियकत्वापत्तेः ज्ञायते घटः स्वयमेव इत्यादि प्रयोगश्च स्यात्। अत्र व्यवस्थायां हरिकारिकापि प्रमाणम्। नाम कुत्र कर्तृस्थक्रिया वक्तव्या कुत्र कर्मस्थक्रिया इति इत्युक्ते तत्र कारिकायाम् उक्तं विशेषदर्शनं यत्र क्रिया तत्र व्यवस्थिता क्रिया व्यवस्था त्वन्येषां शब्दैरैव प्रकल्पिता इत्यस्याः कारिकायाः अर्थः यत्र कर्मणि कर्तरि वा क्रियाकृतः विशेषः कश्चित् दृश्यते तत्र क्रिया व्यवस्थिता इत्युच्यते। नन्वेवं पश्चादिकर्तरि अपि श्रमादिरूप विशेषस्य दर्शनाद् इदम् अयुक्तम्। अत्र आक्षेपः नाम पश्चादिकर्तरि अपि श्रमादिरूप विशेषस्य दर्शनाद् इदं यदुक्तं नाम क्रियाकृत विशेषः कर्तरि कर्मणि वा दृश्यते इति तादृशं तदयुक्तं। किंच चिन्तयति पश्यति इत्यादीनां कर्तृस्थ भावकत्व अनुपपत्तिः स्यात् कर्तरि क्रियाकृत विशेषाभावात्। अतः कारिकायाम् अन्येषां मते क्रिया व्यवस्था त्वन्येषाम् इति अन्येषाम् इत्युक्ते अन्येषां मते इति तत्र योजनीयम्। यत्र कर्तृकर्म साधारण रूपं फलं शब्देन प्रतिपाद्यते सः कर्तृस्थ भावकः यथा पश्यति घटं ग्रामं गच्छति हसति इत्यादौ तत्र विषयता समवायाभ्यां ज्ञानम् उभयनिष्ठं संयोगश्च उभयनिष्ठः। एवं हासोऽपि न हि विषयतावरणभंगावेवं यत्र कर्तृवृत्ति कर्तृवृत्ति नाम कर्तृ अवृत्ति कर्तृवृत्ति कर्मस्थ फलं स कर्मस्थ भावक यथा भिन्नति इत्यादौ न हि द्विधा भवनादि कथमपि कर्तृनिष्ठम् इति हेलाराजेनापि उक्तम्। तथा च आवरणभंगस्य विषयतायाश्च कर्ममात्रनिष्ठत्वात् जानातेरपि कर्मस्थक्रियकत्वापत्तिरित्याशयः। तस्माद् ज्ञाधातोः आवरणभंगरूप फलम् इत्यादिकं यदुक्तं तद् नाङ्गीकरणीयम्। अधुना ज्ञाधात्वर्थः उक्तः इतः परम् ईश पात कृञधात्वर्थ निरूपणं क्रियते तदित्थम्। इच्छतेः इच्छानुकूलं ज्ञानम् अर्थः अतीत अनागतयोरपि नाम भूत भविष्यद
काल संबद्ध वस्तूनां बुद्ध्युपारोहात् तात्कालिक बुद्धि विषयत्वेन फलशालित्वम् इच्छारूप फलाश्रयत्वम् इति उक्तम्। एवमेव पतिः गमिवत् सकर्मकः नरकं पतितः इत्यादि प्रयोगात् विभागजन्य संयोग मात्र परत्वे अकर्मकः विभागजन्यो यह संयोगः तन्मात्र परत्वे न तु तदनुकूल व्यापार परत्वे संयोगस्यैव व्यापारत्वात् इत्यर्थः। क्रयस्तु नाम नुक्रयीकरण इति धातुः। क्रयस्तु उत्पत्ति व्यधिकरण तदनुकूलो व्यापारः अर्थः। उत्पत्ति भिन्नाधिकरण युक्तः तस्याः उत्पत्तेः उत्पत्ति रूप फलानुकूलः व्यापारः क्रयधात्वर्थः इत्यर्थः। यद्यत्र नैयायिक रीत्या क्रयधातोः यत्न रूपं फलमेव अर्थः न तु तदनुकूलो व्यापारः इति स्वीकुर्मः तदा यत्नार्थको यद्धातुः यथा अकर्मकः तद्वत् क्रयधातुरपि अकर्मकः स्यादिति दोषः। किंच कर्मस्थभावकत्वाभावात् कर्मकर्तरी यगाद्यनापत्तिः इत्यपि अपरः दोषः आयाति। अस्य अयं भावः यगाद्यनापत्तिः इति किम् इत्युक्ते कृधातोः यत्नमर्थः तच्च केवलं चेतनवृत्तिः। अचेतने घटादावभावात् यत्नस्य कर्तृमात्र वृत्तितया कर्मस्थ क्रियकत्वाभावात् कर्मवद्भावेन यगाद्यनापत्तौ कर्मकर्तरी क्रियते घटः स्वयमेव इति प्रयोगः न स्यात्। यद्येवं क्रयधातोः उत्पत्तिरूप फलानुकूल व्यापारार्थकत्वे क्रयः निष्पन्नस्य कृतिशब्दस्य कथं यत्नार्थावबोधः इति चेत् उच्यते कृतिरित्यादौ धातूनामनेकार्थत्वात् यत्नमात्रे वृत्तिः। यद्वा यत्नकृतिशब्दयोरपि व्यापार सामान्यवाचितैव। अतएव स्थालीस्थे यत्ने पचिना कथ्यमाने स्थाली पचति इति कारके इति सूत्रे भाष्ये उक्तम्। अत्र यत्ने इत्यस्य व्यापार सामान्यम् इत्यर्थः। एवञ्च एतावता अस्त्यादीनां क्रियात्वोपपादन पुरस्सरम् इष्यादि धात्वर्थ निरूपणं कृतम्। अतः परं धात्वर्थ विषये नैयायिकमतं किं तदनूद्यते। अत्र नव्यनैयायिकाः फलव्यापारौ धात्वर्थः लकाराणां कृतावेव शक्तिः न तु कर्तरी। नानाकृतिषु अनुगतायाः कृतित्वजातेः किंचित् विशेषितायाः शक्यतावच्छेदकत्वे उपस्थितीकृतलाघवं वर्तते। कृतिमतः कर्तृत्वेन तत्र शक्तौ कृतिः शक्यतावच्छेदिका प्रतिकर्तृ भिन्ना भिन्नेति शक्यतावच्छेदक धर्माणाम् आनन्त्येन गौरवात् प्रथमान्त पदेनैव तल्लाभाच्च नाम कृतिमतः बोधाच्च इति। एवञ्च अनन्यलभ्यो हि शब्दार्थः इति न्यायेन कृतिरेव आख्यात प्रत्ययार्थ इति सिद्ध्यति। आख्यातार्थे नाम कृतिरूपे आख्यातार्थे आख्यातार्थः कृतिः इति नैयायिकैः अंगीक्रियते इत्यतः आख्यातार्थे कृतिरूपे धात्वर्थः विशेषणं भवति यथा प्रत्ययार्थे प्रकृत्यर्थः। प्रथमान्तार्थे नाम कर्तरी आख्यातार्थः कृतिः विशेषणं। तेन हि सर्वत्र शाब्दबोधे प्रथमान्तार्थस्य प्राधान्यम्। तत्र अनुकूलत्वम् आश्रयत्वं च संसर्गः। फलं प्रति व्यापारस्य व्यापारं प्रति कृतेः आनुकूल्यं कृतिं प्रति प्रथमान्तार्थस्य आश्रयता इति संसर्गः। फलानुकूलो भवति व्यापारः व्यापारानुकूलैव कृतिः इत्येवं कृत्वा कृतेः आश्रयः कर्ता इति फलव्यापार कृतिकर्तॄणाम् अन्योन्य संबंधः। तथा च चैत्रः पचति इत्यादौ विक्लित्यनुकूल व्यापारानुकूल कृतिमांश्चैत्र इति बोधः। रथो गच्छति इत्यादौ तु रथस्य अचेतनत्वात्
यत्नशून्यत्वेन व्यापारे आश्रयत्वे वा आख्यातस्य लक्षणा तत्र आख्यातस्य व्यापारे अर्थे येन गमनानुकूलो यो व्यापारः तद्युक्तो रथः इत्यर्थः लक्षणया स्वीक्रियते। एवं यदि अश्वासंयुक्ते रथे स्थितेपि रथो गच्छति इति प्रयोगापत्तिरुच्येत तदा अयं विकल्पः यद् आश्रयत्वे लक्षणा तेन आख्यातस्य आश्रयार्थे तिङन्तपदस्य लक्षणा इत्यर्थः तथा सति गमनानुकूल व्यापाराश्रयता युक्तः रथः इत्यर्थः लभ्यते इति नैयायिकाः वदन्ति। उपर्युक्ते नैयायिकमते बहवः दोषाः सम्भवन्ति इति तन्नयुक्तम् इति क्रमेण एकैकं दोषं ग्रन्थकारः यथा सूचयति तदनुगुणं क्रमेण वयमपि पठामः। लकारार्थः कृतिरिति मते युष्मदस्मदोः लकारेण सामानाधिकरण्याभावात् पुरुष व्यवस्था नापत्तेः इति प्रथमः दोषः उक्तः। अयमभिप्रायः अस्य युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः इति सूत्रे युष्मदः तिङ् सामानाधिकरण्यं नाम तिङ्वाच्यकारकवाचि रूपं स्वीक्रियते, वाचित्वरूपं स्वीक्रियते। एवञ्च तिङ्वाच्यकारकवाचिनि युष्मदि उपपदे प्रयुज्यमाने अप्रयुज्यमाने च मध्यमः इति सूत्रार्थः। तार्किकाणां मते लकाराणां कृतेः वाच्यत्वेन कर्तृकारकस्य वाच्यत्वाभावेन कृतेः युष्मदर्थेन सामानाधिकरण्यं न संभवति। कुतः लकाराणां कृतिः अर्थः न तु कर्तादि इति सुलभः अर्थः तेषां मतात् ज्ञातम्। तथा सति मध्यमपुरुषादि व्यवस्था न स्यात् इत्येकः दोषः। एवमेव तत्र यथा लकाराणां स्थाने तिबादयो भवन्ति तेषाम् अर्थश्च कृतिरूपः नैयायिकैः प्रतिपाद्यते तथैव लटः शत्रशानचावप्रथमा समानाधिकरणे इति सूत्रेणापि लकारस्थाने शत्रशानजादयो विधीयन्ते तेषामपि कृतिरर्थः स्यात्। एवञ्च पचन्तं चेत्रं पश्य पचते देवदत्ताय देहि इत्यादौ केवल कृतिमात्र बोधः स्यात्। तव नैयायिकस्य इष्टमेव इदम्। एतेषां कृतिरर्थत्वे अपि तस्याः कृतेः आश्रयाश्रयीभाव संबंधेन कर्मणि चेत्रे संप्रदाने देवदत्ते च अन्वयः भविष्यति। तेन न दोषः इति न वक्तव्यम्। तथा स्वीकृते नामार्थयोः अभेदान्वयो व्युत्पन्नः इति व्युत्पत्तिभंगरूप दोषः स्यात्। तथा हि राजा पुरुषः भूतलं घटः इत्यादि वाक्येभ्योऽपि स्वस्वत्व संबंधेन राजविशिष्टः पुरुषः एवं आधेयत्व संबंधेन भूतल विशिष्टो घटः इति बोधोऽपि स्यात्। शत्रुप्रत्यांत पदार्थस्य देवदत्त पदार्थेन अभेदान्वय एव आश्रयतया अन्वयः अव्युत्पन्नः इत्यभिप्रायः। यदि च उच्येत त्वया नैयायिकेन यत् फलमुखगौरवं न दोषाय इति न्यायेन शत्रादीनां कर्तरि शक्तिः तिबादीनां कृतावेव इति चेत् तदपि वक्तुं न शक्यते। यतः युष्माभिः नैयायिकैः लाघवं दृष्ट्वा स्थानिनां लकाराणामेव वाचकत्वं स्वीक्रियते। एवञ्च यथा लिपिः भिन्ना भिन्ना अपि समानमेव शब्दं स्मारयति तथैव तिबादयः शत्रादयश्च लकारं स्मारयन्ति। एवं लकार एव बोधकः भवति। एवं कर्तरिकृत इति सूत्रेण कर्तरि अर्थे प्रथमं शक्तः स एव लकारः तिबादि प्रत्ययान्ते कृतौ शक्तः इति कथं वक्तुं शक्यते? उभयत्रापि समान एव लकारः स्थानि भिन्न भिन्नार्थं न बोधयेत्। एकस्य शब्दस्य अनेकार्थतायाः अन्याय्यत्वात्। अतः शत्रादीनां स्थले कर्तरि शक्ति
अनन्तरं लकारः तिवादि प्रत्ययान्ते कृतौ शक्तः इत्यादि रीत्या एकस्यैव लकारस्य भिन्ना भिन्ना शक्तिः नैव स्वीकर्तव्या। एवञ्च ये दोषाः लकारार्थः कृतिरिति स्वीकारे आपतन्ति तेषु केषाञ्चित् विवेचनम् अस्माभिः अत्र पाठे कृतम्। इतोपि ये दोषाः अवशिष्टाः तेषाम् अग्रिमपाठे निरूपणं भविष्यति। तथैव आख्यातार्थे धात्वर्थः विशेषणमिति मते प्रथमान्तार्थक मुख्यविशेषक शाब्दबोधाङ्गीकारेऽपि सन्ति दोषाः, तेषाञ्च विवेचनं सर्वम् अग्रिमपाठे वयं करिष्यामः। एतावता तु यज्जातं यदधीतं च अद्य तस्य संक्षेपेण पुनः स्मारणं कार्यते। पाठारंभे अस्त्यादीनां फलमात्रार्थकत्वात् क्रियात्वं न स्यात्, यतः अस्मन्मते फलव्यापारौ धात्वर्थः अतः अस्त्यादीनामपि सत्तार्थत्वात् स्थित्यनुकूल व्यापारार्थत्वाच्च क्रियात्वम्। तत्र कालगत पूर्वापर्यमारोप्य अनेकावस्था कल्पनम् इत्यपि प्रतिपादितम्। ततः प्राचीनानां मते सकर्मकत्वञ्च फलव्यधिकरण व्यापारवाचकत्वं फल समानाधिकरण व्यापारवाचकत्वम् अकर्मकत्वम् इति सकर्मकत्वाकर्मकत्व लक्षणं मुक्त्वा ग्रंथकारमतरीत्या शब्दशास्त्रीय कर्मसंज्ञक अर्थान्वय अन्वयर्थकं सकर्मकत्वं तदनन्वयर्थकत्वम् अकर्मकत्वम् एवञ्च शब्दशास्त्रीय कर्मसंज्ञकार्थान्वयर्थकत्वं सकर्मकत्वं तद्विपरीतं तदनन्वयर्थकत्वम् अकर्मकत्वम् इति। तेन एतादृश अर्थस्वीकारेण किं भवति इत्युक्ते अध्यासिता भूमयः इत्यादौ कर्मणि लकारोपत्तिः, अतः परं ज्ञा ईश पत कृञ धातूनाम् अर्थनिरूपणं कृतम्। तत्र भूषणकारमतरीत्या ज्ञाधातोः आवरणभंगानुकूल व्यापारार्थकत्वे कर्मस्थक्रियाकत्वापत्तिरूपदोषो भवति इति कृत्वा ग्रंथकारेण आत्मनः संयोगानुकूलः व्यापारः ज्ञाधात्वर्थः इति प्रतिपादितम्। एवञ्च कृञधातोः नैयायिकमते यत्नार्थकत्वे तस्य अकर्मकत्वापत्तिः। अतः उत्पत्तिव्यधिकरण तदनुकूलो व्यापारः कृञधात्वर्थः। ततः प्राचीनानां मते सकर्मकत्वञ्च फलव्यधिकरण व्यापारवाचकत्वं फलसमानाधिकरण व्यापारवाचकत्वम् अकर्मकत्वम् इति सकर्मकत्वाकर्मकत्व लक्षणम् उक्त्वा ग्रंथकारमतरीत्या शब्दशास्त्रीय कर्मसंज्ञकार्थान्वयर्थकत्वं सकर्मकत्वं तदनन्वयर्थकत्वम् अकर्मकत्वम् इति प्रतिपादितम्। तेन अध्यासिता भूमयः इत्यादौ कर्मणि लकारोत्पत्तिः, अतः परं ज्ञा ईश पत कृञ धातूनाम् अर्थनिरूपणं कृतं। तत्र भूषणकारमतरीत्यापि ज्ञाधातोः आवरणभंगानुकूल व्यापारार्थकत्वे कर्मस्थ क्रियकत्वापत्तिरूपदोषः भवति इति कृत्वा ग्रंथकारेण आत्मनः संयोगानुकूलो व्यापारः ज्ञाधात्वर्थः इति प्रतिपादितम्। एवमेव कृञधातोः नैयायिकमते यत्नार्थकत्वे तस्य अकर्मकत्वापत्तिः, अतः उत्पत्तिव्यधिकरणः तदनुकूलो व्यापारः कृञधात्वर्थः इति सिद्धान्तितम्। ततः फलव्यापारौ धात्वर्थः इति नव्यनैयायिकाः शाब्दिकानामिव अंगीकुर्वन्ति, तथापि आख्यातार्थः कृतिरित्यादि वैपरीत्येन वदन्ति। ते हि लकाराणां कृतावेव शक्तिः न तु कर्तरि, नानाकृतिषु अनुगतायाः कृतित्वजातेः किञ्चित् विशेषितायाः शक्यतावच्छेदकत्वे उपस्थितिकृतलाघवं वर्तते न तु कर्तरि। आख्यातार्थे धात्वर्थः विशेषणं भवति, प्रथमान्तार्थे आख्यातार्थः विशेषणं भवति। तेन हि सर्वत्र शाब्दबोधे प्रथमान्तार्थस्य प्राधान्यं, तत्र अनुकूलत्वम् आश्रयत्वं च संसर्गः, तथा च चैत्रः पचति इत्यादौ विक्लित्यनुकूल व्यापारानुकूल कृतिमांश्चैत्र इति बोधः
इति वदन्ति ते। तत्र अस्माकं लकारार्थः कृतिरिति स्वीकारे युष्मदस्मदोः लकारेण सामानाधिकरण्येन पुरुषव्यवस्था अनापत्तिः। शत्रुशानजादि स्थलेपि तेषामपि लकारस्थानिकत्वात् कृतिमात्रबोधापत्तिः। एतेन नामार्थयोः अभेदान्वयः व्युत्पन्नः इति व्युत्पत्तिविरोधश्च भवति इत्यनया रीत्या दोषाणां सत्त्वात् नैयायिकमतं निराकृतम्। अग्रिमपाठे इतोपि बहवः दोषाः न्यायमते भवन्ति इति प्रदर्श्यन्ते। अनया रीत्या अयं पाठः अत्र समाप्तः। शुभं भवतु।